श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। முதல் அத்தியாயம் 13வது श्लोकम्। मत्पूर्वैः पालितं पूर्वम् मत्पूर्वैः पालितं पूर्वं मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मया हीनं पुरं हि तत् मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैः मद्भृत्यैस्तैरसद्वृद्धैः मद्भृत्यैस्तैरसद्वृद्धैः वृत्तैः ரெண்டு தா वृत्तैः वृत्तैः धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वम् मत्पूर्वैः पालितं पूर्वं मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मया हीनं पुरं हि तत् मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैः मद्भृत्यैस्तैरसद्वृत्तैः मद्भृत्यैस्तैरसद्वृद्धैः धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मद्भृत्यैस्तैरसद्वृद्धैर्वृत्तैर्धर्मतः पाल्यते न वा मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः
रसवृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे न जाने स प्रधानो मे न जाने स प्रधानो मे शूरो हस्ति सदा मदः शूरो हस्ति सदा मदः शूरो अस्ति सदा मदः मम वैरिवशं यातः मम वैरिवशं यातः मम वैरिवशं यातः तान् भोगानुपलप्स्यते तान् भोगानुपलप्स्यते तान् भोगानुपलप्स्यते न जाने स प्रधानो मे न जाने स प्रधानो मे न जाने स प्रधानो मे शूरो हस्ति सदा मदः शूरो अस्ति सदा मदः शूरो अस्ति सदा मदः मम वैरिवशं यातः मम वैरिवशं यातः मम वैरिवशं यातः तान् भोगानुपलप्स्यते तान् भोगानुपलप्स्यते तान् भोगानुपलप्स्यते न जाने स प्रधानो मे शूरो हस्ति सदा मदः न जाने स प्रधानो मे शूरो अस्ति सदा मदः न जाने स प्रधानो मे शूरो अस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते मम वैरिवशं यातः कान् भोगानुपलप्स्यते मम वैरिवशं यातः कान् भोगानुपलप्स्यते न जाने स प्रधानो मे शूरो हस्ति सदा मदः न जाने स प्रधानो मे शूरो अस्ति सदा मदः न जाने स प्रधानो मे शूरो अस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते मम वैरिवशं यातः कान् भोगानुपलप्स्यते मम वैरिवशं यातः कान् भोगानुपलप्स्यते न जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते न जाने स प्रधानो मे शूरो अस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते न जाने स प्रधानो मे शूरो अस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् ये ममानुगता नित्यम् ये ममानुगता नित्यम् प्रसाद धनभोजनैः प्रसाद धनभोजनैः प्रसाद धनभोजनैः अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं
ध्रुवं तेत्य अनुवृत्तिं ध्रुवं तेत्य कुर्वन्त्यन्यमहीभृताम् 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 ये ममानुगता नित्यम् ये ममानुगता नित्यम् ये ममानुगता नित्यम् प्रसादधनभोजनैः प्रसाद धनभोजनैः प्रसाद धनभोजनैः अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं ध्रुवं तेद्य अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् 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 ये ममानुगता नित्यं प्रसादधनभोजनैः ये ममानुगता नित्यम् प्रसादधनभोजनैः ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् ये ममानुगता नित्यं प्रसादधनभोजनैः ये ममानुगता नित्यम् प्रसादधनभोजनैः ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् अनुवृत्तिं ध्रुवं तेत्य कुर्वन्त्यन्यमहीभृताम् ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यव असम्यग्व्ययशीलैस्तैः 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 कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् सञ्चितस्तोति दुःखेन सञ्चितश्रोति दुःखेन தாவ எழுத்த வேண்டாம் துஹ் இஹ் சொல்லணும் அவ்வளவுதான் சஞ்சிதஸ்தோதி துःखेन सञ्चितश्रोति दुःखेन தாவ அழுத்த வேண்டாம் தாவ அழுத்த வேண்டாம் சஞ்சிதஸ்தோதி துःखेन துஹ் சொன்னும் दुःखेन करेक्ट सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति
క్షయం కోశో గమిష్యతి கேக்குறதா க்ஷயம் கோஷோ நான் மறுபடியும் சொல்றேன் சஞ்சிதஸ்தோதி துக்கேன सञ्चितश्रोति दुःखेन सञ्चितश्रोति दुःखेन క్షయం కోశో గమిష్యతి क्षयं कोशो गमिष्यति क्षयं कोशो गमिष्यति అసమ్యగ్వ్యయశీలైస్తైః असम्यक् व्ययशीलैस्तैः असम्यक् व्ययशीलैस्तैः కుర్వద్భిः సతతం వ్యయం कुर्वद्भिः सततं व्ययम् कुर्वद्भिः सततं व्ययम् సంచితస్తోతి దుఃఖేన सञ्चितश्रोति दुःखेन सञ्चितश्रोति दुःखेन క్షయం కోశో గమిష్యతి क्षयं कोशो गमिष्यति क्षयं कोशो गमिष्यति అసమ్యగ్వ్యయశీలైస్తైః కుర్వద్భిः సతతం వ్యయం असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् సంచితస్తోతి దుఃఖేన క్షయం కోశో గమిష్యతి सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति అసమ్యగ్వ్యయశీలైస్తైః కుర్వద్భిः సతతం వ్యయం असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् సంచితస్తోతి దుఃఖేన క్షయం కోశో గమిష్యతి सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति అసమ్యగ్వ్యయశీలైస్తైః కుర్వద్భిः సతతం వ్యయం సంచితస్తోతి దుఃఖేన క్షయం కోశో గమిష్యతి असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति असम्यक् व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययम् सञ्चितश्रोति दुःखेन क्षयं कोशो गमिष्यति ఏతచ్చాన్యచ్చ సతతం एतच्चान्यच्च सततम् एतच्चान्यच्च सततम् చింతయామాస పార్థివః चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः తత్ర విప్రాశ్రమాభ్యాసే तत्र विप्राश्रमाभ्यासे तत्र विप्राश्रमाभ्यासे వైశ్యమేకం దదర్శసః वैश्यमेकं तदर्शसः वैश्यमेकं तदर्शसः రెండు దాబையும் அழுத்த வேண்டாம் దదర్శసః तदर्शसः ददर्शसः
एतच्चान्यच्च सततम् एतच्चान्यच्च सततम् एतच्चान्यश्च सततम् चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे अत्र विप्राश्रमाभ्यासे तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः वैश्यमेकं तदर्शसः वैश्यमेकं तदर्शसः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः एतच्चान्यश्च सततं शकारं वेण्डाम चिन्तय एतच्चान्यच्च सततं एतच्चान्यच्च सततं चिन्तयामास पार्थिवः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः तत्र विप्राश्रमाभ्यासे वैश्यमेकं तदर्शसः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः अत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः एतच्चान्यश्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भोः सपृष्टस्तेन कस्त्वं भोः सपृष्टस्तेन कस्त्वं भोः हेतुश्चागमनेऽत्र कः हेतुश्चागमनेत्रकः हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं सशोक इव कस्मात् त्वं सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे सपृष्टस्तेन कस्त्वं भोः सपृष्टस्तेन कस्त्वं भोः सपृष्टस्तेन कस्त्वं भोः हेतुश्चागमनेऽत्र कः हेतुश्चागमनेत्रकः हेतुश्चागमनेत्रकः सशोक इव कस्मात् त्वं सशोक इव कस्मात् त्वं
स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे दुर्मना इव लक्ष्यसे सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः स शोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे இந்த 6 ஸ்லோகங்களை வரிசையா சொல்றேன். மத்பூர்வைः பாலிதம் பூர்வம் மயா ஹீனம் புரம் ஹி தத் மத்भृत्यैस्तैरसद्वृत्तैः धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो हस्ति सदा मदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भोः हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री